नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायां प्रकृतिभावप्रकरणे द्वितीयः पाठः। जुलै मासस्य 5 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। प्रकृतिभावप्रकरणे स्मः। तत्र प्लुतप्रगृह्या अचिनित्यम् इत्यनेन प्लुतसंज्ञकस्य प्रगृह्यसंज्ञकस्य च अचिपरे नित्यं प्रकृतिभावः विधीयते। तत्र प्लुते परे यः प्रकृतिभावः तद्विषये गतवर्गे अपश्याम। प्लुतसंज्ञा सूत्राणि तथैव सर्वः प्लुतो विकल्प्यते इति भाष्यं तदनुगुणतया केषाञ्चन प्रयोगाणां समर्थनम् इत्यादि सर्वं दृष्टम्। अधुना प्रगृह्यसंज्ञा निमित्तकः प्रकृतिभावः। तत्र प्रथमं सूत्रमासीत् ईदूदेद् द्विवचनं प्रगृह्यं। तत्र द्विवचनम् इत्यनेन द्विवचनप्रत्ययस्यैव प्रगृह्यसंज्ञा विधीयते, न तु द्विवचनान्तस्य। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा। अतः ईकारान्तस्य उकारान्तस्य एकारान्तस्य च द्विवचनप्रत्ययस्य प्रत्ययः ईकारान्तो उकारान्तो एकारान्तो वा भवेत्, तादृशस्य प्रत्ययस्य प्रगृह्यसंज्ञा विधीयते। तथा सति मणीव इति प्रयोगः कथम् इत्यपि प्रश्नः जागृतः। मणीवोष्ट्रस्य लम्बेते इत्यत्र इति भारते प्रयोगः दृश्यते। मणी इव, मणिः मणि मणयः, मणि इति ईकारान्तं द्विवचनं। तत्र इव शब्दे परे कथं सन्धिः इति पृष्टे तत्र इव शब्दः नास्ति, इवार्थे वशब्दः वाशब्दो वा बोध्यः इत्युक्त्वा तत्र कोशप्रमाणमपि दर्शितम्। इवार्थे वशब्दस्य वाशब्दस्य वा प्रयोगे प्रगृह्यसंज्ञाविधायकम् अग्रिमं सूत्रमस्ति अदसोमात्। अस्मात् परौ अमात् परौ इति जातम्। अस्मात् परौ ईदूतौ प्रगृह्यौ स्तः। अस्मात् नाम अदस् शब्दस्य यः मकारः, तस्मात् परौ ईदूतौ प्रगृह्यौ स्तः इति सूत्रार्थः। रामकृष्णावमू आसाते इति उदाहरणम्। असौ अमू अमि पुल्लिङ्गे प्रथमविभक्तौ द्विवचने अमू इति रूपम्। अदसः मकारात् परयोः ईदूतोः प्रगृह्यसंज्ञा इति विधीयते। तत्र केचन विचाराः मनोरमायाम्। इह एकारो नानुवर्तते असम्भवात् इत्यभिप्रेत्याः ईदूतौ इति। अस्मात् परौ ईदूतौ इति उच्यते। ईदूदेद् इति पूर्वसूत्रे अस्ति, तत एव अनुवर्तते। किमर्थम् एकारस्य ग्रहणं नास्ति चेत् असम्भवात् नाम अदशब्दे मकारात् परस्य एकारस्य सम्भवः एव नास्ति। असौ अमू अमी अमुम् अमू अमून् इत्यादीनि रूपाणि यत्र पश्यामः तत्र मकारात् एकारः कुत्रापि न दृश्यते। अतः ईदूतयोः एव प्रगृह्यसंज्ञा विधीयते अनेन। इह एकारो नानुवर्तते असम्भवाद् इत्यभिप्रेत्याः ईदूताविति। ननु ऊकारानुवृत्तिः व्यर्था। स्त्रियौ फले वा अमू आसाते इत्यत्र पूर्वेणैव सिद्धेः मुत्वस्य असिद्धत्वे अपि एकारान्तत्वात्। अत्र असौ अमू अमी इत्यस्ति।
अमी इत्यत्र बहुवचने मकारात् परस्य ईकारस्य प्रगृह्यसंज्ञा अनेन विधीयते तत्र सार्थक्यमस्ति यतः पूर्वसूत्रेण न सिद्ध्यति द्विवचनं नास्ति इत्यतः यत्र स्त्रीलिङ्गे नपुंसकलिङ्गे वा पश्यामः असौ अमू अमूः अथवा अधः अमू अमूनि इति रूपम् तत्र द्विवचने अमू इत्यस्ति मकारात् परः ऊकारः किन्तु अत्र मुत्वं नाम मकारम् उत्वं च असिद्धम् अदसोसेर् दादुदोमः इत्यनेन मुत्वं विधीयते दकारस्य मकारः तस्मात् परस्य उकारः इति आदेशः तत्र असिद्धत्वे अपि मुत्वस्य असिद्धत्वे कथं रूपम् इति पश्यामश्चेत् अदस् शब्दः तस्मात् परः औ प्रत्ययः तदानीनामः इत्यनेन त्वं पररूपम् अद औ इत्यस्ति औङापः इत्यनेन स्त्रीलिङ्गे टाप् प्रत्ययः भवति अदा औ इति स्थिते औङापः इत्यनेन शी आदेशः नपुंसकलिङ्गे नपुंसकाच्च इत्यनेन औङः शी आदेशः अद ई आद्गुणः इत्यनेन गुणे कृते अदे इत्यस्ति अस्यां स्थितौ दसोसेर् धातुदोमः इत्यनेन मुत्वे अमू इति भवति अत्र यद्यपि मुत्वम् असिद्धं तथापि पूर्वावस्था का अस्ति अदे इत्यस्ति अदे इति स्थिते द्विवचनम् एकारः अतः ईदूदे द्विवचनं प्रगृह्यम् इत्यनेनैव प्रगृह्यसंज्ञा सिद्ध्यति किमर्थम् ऊकारस्य अनुवृत्तिः इति प्रश्नः अत एव पुल्लिङ्गे प्रयोजनम् अस्ति अर्थात् अदसः मात् परस्य ऊकारस्य प्रगृह्यसंज्ञायां प्रयोजनं स्त्रीलिङ्गे वा नपुंसकलिङ्गे वा न दृश्यते किन्तु पुल्लिङ्गे दृश्यते पुल्लिङ्गे कथमस्ति अदस् औ अद औ अनन्तरम् अदौ इत्यस्ति सत्यं किल तत्र शी आदेशः न भवति पुल्लिङ्गे श्यादेशस्य प्रसक्तिर्नास्ति अदौ इति स्थिते ततः मुत्वे अमू इति भवति मुत्वं तु असिद्धम् अतः ईदूदे द्विवचनं यद्यपि द्विवचनं तथापि उकार आदेशस्य असिद्धत्वात् तत्र औकारः अस्ति इति विचिन्त्य पूर्वसूत्रं न प्रवर्तते ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन प्रगृह्यसंज्ञा न भवति तत्र अरसोमात् इत्यनेन प्रगृह्यसंज्ञा सिद्ध्यति अतः यद्यपि त्रिषु लिङ्गेषु द्विवचनं रूपम् अमू इत्येव तथापि ऊकारस्य प्रगृह्यसंज्ञाविधानस्य प्रयोजनम् अरसोमात् इत्यत्र मात् परस्य ऊकारस्य प्रगृह्यसंज्ञाविधानस्य प्रयोजनं पुल्लिङ्गे एव दृश्यते न तु स्त्रियां नपुंसके वा इति अभिप्रायः ननु ऊकारानुवृत्तिः व्यर्था स्त्रियौ फले वा अमू आसाते इत्यत्र पूर्वेणैव सिद्धेः मुत्वस्य असिद्धत्वे अपि एकारान्तत्वात् अतः रामकृष्णाविति पुंसि पूर्वेण न सिद्ध्यति औकारान्तत्वात् इति भावः मुत्वात् पूर्वम् अदौ इति औकारान्तत्वात् ईदूदे इत्यनेन न सिद्ध्यति मुत्वे कृते अदसोमात् इत्यनेन प्रगृह्यसंज्ञा करणीया अदसोमात् इति सूत्रं प्रति तु मुत्वमीत्वे न असिद्धे आरम्भसामर्थ्यात् अत्र एकः प्रश्नः अरसोसेर् धातुदोमः इत्यनेन मुत्वं क्रियते एतैद्बहुवचने इत्यनेन मीत्वं वा क्रियते तदुभयं त्रिपाद्याम् अस्ति ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं प्रति तदसिद्धम् अत एव अनेन सूत्रेण प्रगृह्यसंज्ञा इति उक्तम् इदानीम् एतत् सूत्रं प्रति अपि असिद्धं किल मुत्वं मीत्वं च इति प्रश्नः ईदूदे द्विवचनं प्रगृह्यम् इति प्रथमाध्याये प्रथमपादे 11 सूत्रम् इदं 12 सूत्रम् उभे सूत्रे प्रति अरसोसेर् धातुदोमः इति सूत्रम् असिद्धमेव तथा सति एतत् सूत्रं प्रति अपि यदि मुत्वं मीत्वं च सिद्धं तर्हि अत्र किमस्ति
अमु आसाते इत्यत्र अदौ इति औकारमेव पश्यति अत्र मात् परस्य ऊकारस्य अभावात् अनेन सूत्रेण वा कथं प्रगृह्य संज्ञा इति प्रश्ने अदसोमात् इति सूत्रं प्रति तु मुत्वमीत्वे न असिद्धे आरम्भसामर्थ्यात् यतः यदि मुत्वं मीत्वं वा असिद्धं स्यात् तर्हि अदसोमात् इति सूत्रं व्यर्थं कुत्रापि मकारस्यैव सम्भवः नास्ति यदि मुत्वम् असिद्धं तर्हि कुत्रापि अदशब्दे मकारस्य सम्भवः एव नास्ति तस्मात् परयोः ईडूतोरपि सम्भवो नास्ति तथा सति अदसोमात् इति सूत्रं किमर्थम् आरम्भसामर्थ्यात् एतत् सूत्रं प्रति मुत्वमीत्वे न असिद्धे ईरूदे द्विवचनं प्रगृह्यम् इत्यस्य तु अन्यानि उदाहरणानि सन्ति अतः तद्विषये मुत्वस्य मीत्वस्य च असिद्धत्वम् अस्ति अदसोमात् इति सूत्रं प्रति असिद्धत्वं नास्ति इति सिद्धान्तः अलसोमात् इति सूत्रं प्रति तु मुत्वमीत्वे न असिद्धे आरम्भसामर्थ्यात् ततः सिद्धान्तकौमुद्यां पङ्क्तिः मात् किम् अमुकेऽत्र असति माद्ग्रहणे एकारोऽप्यनुवर्तेत अदसोमात् इति उच्यते किमर्थम् इति प्रश्नः यतोहि अदशब्दे ईकारः उकारो वा सर्वदा मकारात् परः एव श्रूयते अमु अमी इत्यादि सर्वत्र मकारात् परौ एव ईदूतौ एकारो वा तथा सति किमर्थं मात् इति विशेषणम् इति प्रश्नः अमुकेऽत्र इति उदाहरणं क्रियते अदशब्दात् अकच् प्रत्ययः क्रियते अव्ययसर्वनाम्नाम् अकच् प्राक्टेः अदकस् इति शब्दः तस्य बहुवचने अमुके इति रूपम् असति मात् ग्रहणे यदि अदसो मात् इत्यत्र मात् इति नास्ति तदा किं भवति अदसः इति सूत्रम् अर्थात् अदसः ईदूदेद् इति अनुवर्तते अदशब्दे ये ईकार ऊकार एकाराः तेषां प्रगृह्यसंज्ञा इति स्यात् यद्यपि ईकार ऊकारौ सर्वदा अदशब्दे मकारात् परौ तथापि एकारः क्वचित् मात् परः नास्ति अमुके इत्यत्र अकत्सहितस्य बहुवचने अमुके इति रूपं तत्र एकारः ककारात् परः अस्ति यदि माद्ग्रहणं नास्ति यदि केवलम् अदसः इति सूत्रं तदा ईदूदेद् इति अनुवर्तते अदशब्दस्य ई उ अदशब्दस्य ईकार उकार एकाराणां सर्वेषां प्रगृह्यसंज्ञा विधीयेत तथा सति अमुकेऽत्र इत्यत्रापि किं स्यात् प्रगृह्यसंज्ञा स्यात् इदानीं किं जातं यदा माद्ग्रहणं कृतम् अदसो मात् इति तदा मकारात् परत्वेन एकारः कुत्रापि न श्रूयते इत्यतः एकारग्रहणं नास्ति इति अस्मात् परौ ईदूतौ इति उक्तम् असति मात् ग्रहणे यदि मात् इति नोच्यते तदा ईदूदेद् इति सर्वमनुवर्तते तथा सति अमुकेऽत्र इत्यत्र प्रगृह्यसंज्ञा स्यात् इति आक्षेपः एकारोऽपि तथा च एकार अननुवृत्ति तात्पर्यग्रहणफलकं माद्ग्रहणं कृतम् इत्यनेनैव एकारः नानुवर्तते इति ज्ञायते इत्यर्थः अत्रेदं चिन्त्यम् ईरूत् सप्तम्यर्थे प्रगृह्यम् अदसः एच्छद्विवचनम् इत्येव कुतो न सूत्रितम् अत्र दीक्षिताः सूत्रक्रमे किञ्चित् भेदं प्रदर्शयन्ति इदानीं कथमस्ति प्रगृह्यसंज्ञा प्रकरणम् ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एकाजनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उन्यः उ ईदूतौ च सप्तम्यर्थे एवं 9 सूत्राणि सन्ति प्रगृह्यसंज्ञा प्रकरणे प्रथमं सूत्रमस्ति ईदूदे द्विवचनं प्रगृह्यम् द्वितीयम् अदसोमात् अन्तिममस्ति ईदूतौ च सप्तम्यर्थे सप्तम्यर्थे ईकार ऊकारयोरेव प्रगृह्यसंज्ञा विधीयते
दीक्षिताः वदन्ति अत्र सूत्रक्रमे किञ्चित् परिवर्तनं कुर्मः। आदौ ईदूत् सप्तम्यर्थे प्रगृह्यम्। अन्तिमं सूत्रमस्ति किल ईदूतौ च सप्तम्यर्थे इति, तत् प्रथमं कुर्मः। ईदूत् सप्तम्यर्थे प्रगृह्यम्। ततः अदसः नाम अदसः ईदूत् इति अनुवर्तते, प्रगृह्यम् इत्यपि अनुवर्तते। अदशब्दे ईकार उकारयोः प्रगृह्य संज्ञा। एच्च द्विवचनं तृतीयमस्ति एत् च इत्यनेन ईदूतौ इत्यपि अनुवर्तते, ईदूत् इत्यपि। अतः ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्य योऽर्थः सः अनेन सिद्ध्यति, एच्च द्विवचनम् इत्यनेन। अत्र इदं चिन्त्यम्, ईदूत् सप्तम्यर्थे प्रगृह्यम् अदसः एच्च द्विवचनम् इत्येव कुतो न सूत्रितम्? किमर्थं पाणिनिः तथा सूत्रं न प्रणिनाय? तेन किं सिद्ध्यति? एवं हि पूर्वसूत्रस्थं ईदूद्ग्रहणं प्रकृत्यसूत्रे माद्ग्रहणं च मास्तु लाघवं सिद्ध्यति। किमर्थम्? इदानीं यथा अस्ति सूत्रक्रमः, तदा ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र एकवारम् ईदूद्ग्रहणमस्ति, ईदूतौ च सप्तम्यर्थे इत्यत्र पुनः ईदूद्ग्रहणम् अस्ति। एवं सूत्रिते ईदूत् सप्तम्यर्थे प्रगृह्यम् इत्यादि सूत्रिते एकवारमेव ईदूद्ग्रहणमस्ति। अतः एकम् ईदूद्ग्रहणं निवारयितुं शक्यते, तेन लाघवम्। प्रकृतसूत्रे माद्ग्रहणं च मास्तु। अस्मिन् अदसो मात् इत्यत्र माद्ग्रहणस्य किं प्रयोजनम्? एकार अननुवृत्तिः प्रयोजनम् इति उक्तम्। इदानीं तु अदसः इत्यत्र ईदूत् इत्येव अनुवर्तते, एकारः नास्त्येव, अतः माद्ग्रहणमपि नावश्यकम्। एवं हि पूर्वसूत्रस्थम् ईदूद्ग्रहणं प्रकृतसूत्रे माद्ग्रहणं च मास्तु, एकदेशानुवृत्तिक्लेशोऽपि नेति। अनन्तरं तत्र किं जातम्? ईदूदेद् इति समस्तं पदम्। अष्टाध्याय्यां यत्र यत्र अनुवृत्तिः तदा पूर्णस्य पदस्यैव अनुवृत्तिः प्रायेण दृश्यते। पदैकदेशस्य पदस्य समस्तपदस्य एकः भागः अनुवर्तते इति तु बहु न्यूनं। तदेव वयम् एकदेशानुवृत्तिः इति वदामः। एकदेशानुवृत्तिः क्लेशाय एव कथञ्चित् समर्थनीयम्। अत्र यथा माद्ग्रहणं प्रमाणत्वेन स्वीकृत्य एकदेशानुवृत्तिः समर्थिता, प्रायेण सर्वत्र पूर्णस्यैव पदस्य अनुवृत्तिः स्वीक्रियते। अत्र तु एकदेशानुवृत्तिः अस्ति, तस्य समर्थनमपि क्लेशाय। एवं लाघवमस्ति, ईदूद्ग्रहणं माद्ग्रहणं च मास्तु इति लाघवम्, एकदेशानुवृत्तिक्लेशः अपि नास्ति। अतः तथैव कुतो न सूत्रितं पाणिनिना इति प्रश्नः। So he stops with a question, why not? Which means he thinks that this sutranyasa would be better to phrase it this way. Idut saptamyarthe pragrihyam adasaha and echa dvivachanam. So why did Panini not do it that way? Well, Panini only should answer. Okay. There is one possible thing why Panini actually did it this way. See, Pragrihya Samya which we see in the Loka is through Idude Dvivachanam Pragrihya. That is the most important Pragrihya Samya that we see in usage in classical Sanskrit. Idut Saptamyarthe occurs only in the Vedas. It's only in the Vedas where we have Saumo Gauri Adhishritaha, where there is a sutra called Supam Suluk, where we delete the supratyaya and still we assume Gauri there is Saptamyanta as Gauryam. So the pratyaya has been deleted and it is still Saptamyartha. That is why we have that sutra. The actual Pragrihya Samya which we use in Loka is through Idude Dvivachanam Pragrihya, whatever is seen by that sutra. So it is probably why he calls that Pragrihya first, defines that first, and then moves on to other prayogas which are found rarely or only in the Vedas. That probably might be one reason why Panini defines Idude Dvivachanam Pragrihya as the main Pragrihya Samya. I mean, that's just my, that's not Nikshita's, it's not an answer to this anyway. That's what I thought when I read this. Okay. So if you have any other thoughts, you are welcome to share them. I would like to know. Any questions or any on this?
अग्रे सरामः शे इति अग्रिमं सूत्रम् छान्दसमपि इदं सन्दर्भशुद्ध्यर्थम् उक्तम् सुपां सुलक् पूर्वसवर्णात् शे याडाड्या या जालः इति सूत्रम् तत्र सुप्रत्ययानां छन्दसि अर्थात् वेदेषु बहुविधाः आदेशाः दृश्यन्ते सुपां सु इत्येव सर्वेषाम् आदेशः अथवा लुक् लोपः शे इति आदेशः शे याडाड्या या जालः इत्यादि बहुविधाः आदेशाः सर्वेषां सुप्रत्ययानां वेदेषु दृश्यन्ते तत्र शे इति एकः आदेशः प्रत्ययस्य स्थाने सुप्रत्ययस्य शे इति आदेशः अस्मे इन्द्रा बृहस्पति इति उदाहरणं दत्तम् अस्मभ्यम् इत्यर्थे अस्मे इति प्रयोगः दृश्यते शे इत्यत्र शकारस्य इत् एकारः एव अवशिष्यते इदानीं सिद्धान्तकौमुद्यां पश्यामः केवलं वैदिकं यत् सूत्रं तत् मध्ये नोद्ध्रियते यस्य लोके वेदे च प्रयोगः तेषाम् उद्धरणं भवति केवलं वैदिकप्रयोगसम्बद्धानि यानि सूत्राणि तानि वैदिकप्रकरणे एव उक्तानि तर्हि एतत् सूत्रम् अत्र किमर्थम् उक्तम् इति प्रश्नः छान्दसमपि इदं सन्दर्भशुद्ध्यर्थम् उक्तम् प्रगृह्यसंज्ञाप्रकरणे यानि सूत्राणि तानि सर्वाणि अत्रैव उच्यमानानि सन्ति दीक्षितैः अतः तेन सह एतदपि भवतु प्रगृह्यसंज्ञा नाम एतावदेव इति सम्यक् अवगमनार्थम् अत्र स्थापितम् इत्यर्थः वस्तुतस्तु अनुकरणार्थतया लोकार्थमपि सम्भवत्येव किञ्च एतत् अस्य प्रयोगः केवलं लोके इति नास्ति लोके केवलं वेदे इति नास्ति लोके अपि सम्भवति कुत्र अनुकरणस्थले यत्र वैदिकशब्दानाम् अनुकरणं क्रियते यथा त्वेरायो मेराय इति सूत्रमस्ति क्षम्यताम् इति वेदेषु दृश्यते तत्र त्वे इति मे इति अनुकरणे प्रयोजनलाभात् यत्र पदपाठः अथवा विकृतिपाठः क्रियते तत्र त्वे इति क्वचित् अवग्रहः क्रियते एवं मे इति तादृशस्थलेषु त्वे इति मे इति स्थिते वैदिकः न अयं प्रयोगः संहितापाठः एव वैदिकः त्वे इति मे इति इत्यादि यत्र इति शब्दः योज्यते सः वैदिकप्रयोगः न लौकिकप्रयोग एव वैदिकस्य अनुकरणं तत् तत्रापि प्रगृह्यसंज्ञा भवेत् इत्येतदर्थम् अस्य लोकेऽपि प्रयोजनं दृश्यते इति दीक्षितानां मतम् वस्तुतस्तु अनुकरणार्थतया लोकार्थमपि सम्भवत्येव त्वेरायो मेराय इत्यादौ त्वे इति मे इति इत्यनुकरणे प्रयोजनलाभात् अस्मे इन्द्रा बृहस्पति इति सूत्रस्य उदाहरणम् अस्मे इति अस्मभ्यम् इत्यर्थः चतुर्थी बहुवचने भ्यस् प्रत्ययस्य स्थाने शे इत्यादेशः भ्यसः सुपां सुलुक् इति शे आदेशः शेषे लोपः इत्यनेन अस्मद् शब्दे मकारात् परस्य लोपः अस्म ए अस्मे इति रूपम् अग्रिमं सूत्रमस्ति निपात एका जनाङ् एकोज् निपातः आङ् वर्जः प्रगृह्यः स्यात् यस्मिन् निपाते एकः एव अजस्ति अर्थात् एकाज्रूपः निपातः आङ् वर्जः आङ् भिन्नः प्रगृह्यसंज्ञको भवति इ विस्मये उ वितर्के इ इन्द्रः उ उमेशः उदाहरणं तु इ इन्द्रः उ उमेशः इति इ इति निपातः विस्मयार्थकः आङ्ग्लभाषायाम् ओ एच् इति एकः अस्ति किल विस्मयार्थे तादृशः इ इति निपातः उ वितर्के वितर्कः नाम प्रश्नः उमेशः वा इति प्रश्नार्थके उ उमेशः इति प्रयोगः तत्र एकाज् निपातः इ इति उ इति तयोः प्रगृह्यसंज्ञा अचिपरे पृथक्प्रगृह्याचिनित्यम् इति प्रकृतिभावः अनाङ् इति पर्युदासादेव अज्रूपनिपाते लब्धे निपातग्रहणम् उत्तरार्थम् स्पष्टतार्थम् इह इव कृतम्
किमस्ति निपात एका जनाङ् इत्यस्ति अत्र केवलम् एका जनाङ् इत्येव अलम् एकाच् अनाङ् आङ् भिन्नः एकाच् प्रगृह्यसंज्ञको भवति आङ् भिन्नः इति यत्र निषेधः अस्ति निषेधः तत् सादृश्यमपि अवगमयति इति परिभाषा अस्ति अर्थात् अब्राह्मणं न हि अब्राह्मणमानय इत्युक्ते लोष्ठमानीय कृति भवति अब्राह्मणमानय इति कश्चित् वदति तदा कः आनीयते ब्राह्मणभिन्नः कश्चन मनुष्यः एव आनीयते न तु लोष्ठं लोष्ठं नाम मृत्पिण्डः तदपि अब्राह्मण एव दट् इस् आल्सो अब्राह्मण न ब्राह्मणः अब्राह्मणः एनीथिंग in the world which is not a Brahmin can be called an abrahmana. But what happens? Abrahmana manaya, if that is the statement, somebody will bring a man who is not a Brahmin. Nobody will bring something, some random object and say this is a Brahmana. That is how it works. Brahmana bhinnaha, Brahmana sadrishaha. So who is not a Brahmin, but he is like a Brahmin. That is the difference between the two is only with that attribute of Brahmin. That is, he is still a man who is not a Brahmin. अतः अत्रापि अनाङ् इति युक्ते आङ् भिन्नः कः निपातः आङ् भिन्नः आङ् सदृशः सादृश्यं निपातत्वेन so even if he just says ekach anang because of the nishedha called anang we will still get the artha that an ekach nipata which is not ang will get pragrihya samya anang iti paryudasadeva paryudasaha nama nishedha nai निषेधः यत्र क्रियते तत्र द्वेधा अर्थः पर्युदासः प्रसज्य प्रतिषेधः इति अस्ति तत्र पर्युदासः नाम निषेधः इत्येव अर्थः अनाङ् इति पर्युदासादेव अज्रूपनिपाते लब्धे निपातग्रहणम् उत्तरार्थम् अतः वस्तुतः अस्मिन् सूत्रे निपातग्रहणं नापेक्ष्यते अग्रिमसूत्रे ओत् इत्यत्र ओदन्तः निपातः इत्यत्र आवश्यकम् अज्रूप निपाते लब्धे निपातग्रहणम् उत्तरार्थं स्पष्टतार्थम् इह इव कृतम् कथञ्चित् उत्तरार्थं करणीयमेव अत्रापि स्पष्टता भवतु so to reduce that one effort in assuming in looking at the paryudasa and then inferring that this is only for nipata to prevent that for clarity he has included it here अनाङ् इति पर्युदासादेव अज्रूप निपाते लब्धे निपातग्रहणम् उत्तरार्थं स्पष्टतार्थम् इह इव कृतम् अनाङ् इत्युक्तेः अङिदाकारः प्रगृह्य एव कौमुद्याः एव पङ्क्तिः इट् सेस् अनाङ् आ इत्येव निपातः सः द्विविधः आङ् इति ङित् एकः आ इत्येव अङित् एकः so there are two ekaj nipatas called a one of them is nit the other is angit anang ityuktehe angidakaraha an akara nipata which is not nit pragrihya eva a evannu manyase iti udaharanam a evam iti पूर्वं प्रक्रान्तस्य वाक्यार्थस्य अन्यथात्वद्योतकः अयम् आकारः आकारः अत्र आकारस्य कः अर्थः पूर्वं प्रक्रान्तस्य वाक्यस्य वाक्यार्थस्य अन्यथात्वद्योतकः पूर्वम् इत्थं न अमंस्थाः इदानीं तु एवं मन्यसे so the a here it denotes a change in what was said earlier. So what is the meaning of this a evannu manyase you think so, which means you did not think so earlier, you are now changing your stance. That is the meaning which is conveyed by this nipata, which is akara. Purvam prakrantasya vakyarthasya anyathatva-dyotakah. So that we will understand only based on the context, what was there. So this akara is indicative of that. So a evam nu manyase, this is angit, that is not ngit, and therefore it is pragrihya and there is no sandhi. A evam kila tat. So this is another example. Atra tu a evam kileti smaranadyotakah ayam akaraha. A
that is right. So when you say that, you are remembering something. You are saying that. So smarane ayam akaraha. So there is one karika which he quotes next, which says, where is akara ngit? Where is it angit? Kutra akaraha ngit bhavati, kutra angit iti. Tatra vakya smaranayor angit ityasti. Smarane yaha akaraha saha angit. Atayeva pragrihya samyakaha sandhirna bhavati. Vakye तदेव वाक्यार्थस्य अन्यथात्वद्योतकः इति उक्तम् अतः वाक्यार्थस्य विषयकः यः आकारः सः अपि अनित् अत एव प्रगृह्य सम्यकः प्रकृतिभावोऽपि दृश्यते ङित् तु न प्रगृह्यः यत्र ङित् आकारः तत्र प्रगृह्य संज्ञा नास्ति ईषदुष्णम् ओष्णम् आ उष्णम् इति स्थिते गुणसन्धौ ओष्णम् इति जातम् ईषदर्थे आकारस्य प्रयोगः वाक्यस्मरणयोर् अङित् अन्यत्र ङित् इति विवेकः so in vakya and smarana where you have akara that is an angit akara and will get pragrihya samnya अन्यत्र ङित् अन्येषु अर्थेषु यत्र अस्ति तत्र ङित्वम् वाक्ये इत्यादि तथा च भाष्यम् भाष्ये एवं दृश्यते ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोर् अङित् ईषदर्थे ईषत् नाम किञ्चित् इत्यर्थः क्रियायोगे क्रियया सह यथा आगच्छति इत्यादिषु उपसर्गत्वेन मर्यादा अभिविधौ मर्यादायाम् अभिविधौ मर्यादा and अभिविधि are a limit मर्यादा is an exclusive limit तेन विना मर्यादा तेन सह अभिविधिः यथा आबालम हरिभक्तिः इत्युक्ते बालान् आरभ्य so including boys there is haribhakti amukti samsarah samsara is still mukti that is it does not include mukti so once you have mukti there is no samsara so it's an exclusive limit amukti samsara is called maryada abalam haribhakti is called abhividhi मर्यादा अभिविधौ च यः एतमातं ङितं विद्यात् so this atam नाम आकारं ङितं विद्यात् वाक्यस्मरणयोः अङित् वाक्ये स्मरणे वा यः आकारः सः अङित् इति भाष्ये उक्तम् अत्र प्रश्नः ईषदर्थे क्रियायोगे मर्यादाभिविधौ ङित् वाक्यस्मरणयोर् अङित् इति उक्तम् एतद् भिन्नः अपि आकारः दृश्यते we do find akara nipata which is other than any of these meanings that is it is neither vakya smarana nor included in ishadarthe kriya yoge maryada abhividho then what about that is that nit or angit iti prashnah atah vadati atra angillakshane eva tatparyam laghavat so he says the intention of this is to define what is angit vakya smaranayor angit that is laghava because ang in that is a which is not ngit is found only in these two vakya and smarana okay so the intention of this is not to list all the meanings where it is ngit and every case where there is angit it is only to define what is angit which is vakya and smarana which means all the rest of the meanings including these meanings of ngit are given only as an example ishadartha kriya yoga maryada abhividhi if there are any other meanings in which a is used that will also be ngit okay because the definition here is only for angit atra angillakshane eva taparyam laghavat anyasya ngitvam tu arthasiddham so vakyasmaranayor angit ityukte anyatra ngit iti arthat siddhyati kutra kutra iti na vaktavyam always we do an exception for that which is lesser in number I mean we define if there are vakye smarane angit that is the exception only in two cases everywhere else it is ngit so you do not need to list all cases where it is ngit you just have to say in these two cases it is angit the rest is ngit is assumed because of arthat siddhyati right ishadartha ityadistu avayutya anuvadah avayutya nama amshatah नाम पूर्णं यत्र यत्र आकारः ङित् तत्सर्वं न उच्यते अंशतः उदाहरणमात्रं प्रदर्श्यते एतादृशेषु अर्थेषु यः आकारः सः ङित् इति एवं च
किमर्थम् एतत् सर्वम् उच्यते अभ्र आ अपः इत्यत्र सप्तम्यर्थवृत्तेः अपि आकारस्य अभ्र आ अपः इत्यत्र सप्तम्यर्थे आकारः अस्ति एतेषु नान्तर्भवति it is not included in any of these so is it nit or angit so it is nit because वाक्यस्मरणयोरेव अङित् अन्यत्र सर्वत्र ङित् इति उक्तत्वात् एवञ्च अभ्र आ अपः इत्यत्र सप्तम्यर्थवृत्तेः अपि आकारस्य ङित्वात् आङोनुनासिकश्छन्दसि इति प्रवर्तते सो आङः अनुनासिकः इति विधिः अस्ति आङः नाम यः ङित् आकारः तस्य अनुनासिकः इति सूत्रमस्ति यदि अयम् आकारः अङित् तर्हि अत्र आनुनासिक्यं न स्यात् अयम् आकारः ङित् अर्थात् वाक्यस्मरणे विहाय अन्यत्र सर्वत्र ङित् इति उक्तत्वात् अयमपि आङ् अतः आङोनुनासिकश्छन्दसि इत्यनेन आनुनासिक्यं भवति इत्यर्थः okay any questions योगेश महोदय प्रश्नः अस्ति वा न श्रूयते न श्रूयते प्रश्नः अस्ति चेत् कृपया लिख्यताम् So if you have any questions, please write it and send. We will discuss it. ओत् इति अग्रिमं सूत्रम् ओदन्तो निपातः प्रगृह्य स्यात् निपातः इत्यनुवर्तते ओकारान्तस्य निपातस्य प्रगृह्यसंज्ञा विधीयते अहो ईशाः इत्युदाहरणम् एकाच् नास्ति तथापि ओदन्तस्य ओदन्तत्वात् अनेन सूत्रेण प्रगृह्यसंज्ञा भवति निपातः किं देवोऽसि निपातः इत्यनुवर्तते एव देवोऽसि इत्यत्र देवो असि इत्यस्ति ओकारः अस्ति ओदन्तः किन्तु निपातः न अतः अत्र प्रगृह्यसंज्ञा न भवति वायवायाहि वायो आयाहि तस्यते अवादेशः भवति निपातस्यैव प्रगृह्यसंज्ञा सम्बुद्धौ शाकल्यस्य इतौ अनार्षे इति अग्रिमं सूत्रम् सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः अवैदिके इतौ परे ओत् इति अनुवर्तते सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः विकल्पेन प्रगृह्यसंज्ञा शाकल्यस्य इति उक्तत्वात् तन्मते एव प्रगृह्यत्वम् अनार्षे इतौ ऋषिः नाम वेदः इति वदति सः अवैदिके इतौ परे अवैदिके इति शब्दे परे विष्णो इति इत्यस्ति विष्णो इति संबोधनं हे विष्णो इति इत्यस्ति विष्णो इति प्रगृह्यत्वे प्रकृतिभावे विष्णो इति रूपम् तदभावे विष्णविति इति अवादेशः क्रियते विष्णव इति तत्र लोपशाकल्यस्य इत्यनेन वैकल्पिके वकारलोपे विष्ण इति रूपत्रयम्
प्रकृतिभावपक्षे एकं रूपं सन्धौ रूपद्वयम् ऋषिः नाम वेदः अत्र अनार्षे इत्यस्ति तत्र ऋषिशब्दस्य वेदः इत्यर्थः ऋषिः वेदः तदुक्तं ऋषिणा इत्यादौ तथा दर्शनात् वेदे उक्तम् इत्यर्थे तदुक्तं ऋषिणा इति उच्यते अतः अवैदिके इति शब्दे अनार्षे इत्यस्य अवैदिके इत्यर्थः स्वीक्रियते सम्बुद्धौ किम् अहो इति सो अहो इति इत्यस्ति अहो इत्यत्र ओकारः अस्ति निपातः ओत् इत्यनेन नित्यं प्रगृह्यसंज्ञा प्राप्नोति अनेन विकल्पेन भवति शाकल् इति शब्दे परे अनेन सूत्रेण विकल्पः अत्र परत्वात् विकल्पः मा भूत् परत्वात् अस्यैव प्रवृत्तौ विकल्पेन स्यात् तन्निवारणार्थं सम्बुद्धावेव ओकारः यः ओकारः तस्यैव अनेन उच्यते यत्तु ओत् इत्यत्र निपातानुवृत्तेः इह च सम्बुद्धिग्रहणस्य प्रत्युदाहरणं वृत्तादौ उक्तं गवित्ययमिति तन्न इदानीमत्र ओत् इत्यस्य किं प्रत्युदाहरणं दत्तं दीक्षितैः देवोऽसि देवो असि वायवायाहि इति उदाहरणं दत्तं तत्र उभयत्र सम्बोधनमस्ति क्षम्यतां देवोऽसि इत्यत्र सम्बोधनं नास्ति देवो असि अत्र वायवायाहि इत्यत्र सम्बोधनमस्ति उभयत्रापि निपातत्वं नास्ति इत्यतः एव प्रगृह्यसंज्ञा न सम्बुद्धौ शाकल्यस्येतावनार्षे इत्यत्र प्रत्युदाहरणं दत्तम् अहो इति निपातः न तु सम्बुद्धौ ओकारः तत्रापि यदि अत्र सम्बुद्धौ इति नोच्यते तर्हि तत्रापि परत्वाद् विकल्पेन प्रगृह्यसंज्ञा स्यात् इति प्रत्युदाहरणं दत्तम् वृत्तिग्रन्थे किं प्रत्युदाहरणं दीयते गवित्ययमिति गो इति अयं गवित्ययमाह इति उदाहरणं दीयते तत्र गो इति इत्यत्र किं निपातः नास्ति अतः ओत् इत्यनेन प्रगृह्यसंज्ञा न भवति सम्बोधनं न अतः सम्बुद्धौ शाकल्यस्येतावनार्षे इत्यनेन प्रगृह्यसंज्ञा न भवति गवित्ययम् इति उदाहरणं दत्तं तन्न तदुदाहरणम् उभयोः प्रत्युदाहरणम् एकमेव दत्तं तदुदाहरणं न सङ्गच्छते किमर्थं तत्र प्रगृह्यसंज्ञा सत्त्वेऽपि प्रकृतिभाव अप्रसक्तेः सो गवित्ययमाह इत्यत्र यद्यपि प्रगृह्यसंज्ञा स्यात् तथापि प्रकृतिभावस्य प्रसक्तिः नास्ति The pratyudahara should be selected in that way that if whatever is being questioned, say you are asking sambuddhau iti kimartham iti uktva gavityamaha iti ukte korthaha, yadi sutre sambuddhi shabdaha nasti tarhi atra pragrihya samnya syat. Pragrihya samnya syat ityasya korthaha prakriti bhavopi syat ityarthaha. Tadrishameva pratyudaharanam chetavyam. अत्र तु गवित्ययमाह इत्यत्र प्रगृह्य संज्ञा सत्त्वेपि सम्बुद्धौ इति यदि नास्ति तर्हि स प्रगृह्य संज्ञा अस्ति इति यद्यपि चिन्तयामः तथापि प्रकृतिभाव अप्रसक्तेः अत्र प्रकृतिभावस्य प्रसक्तिः नास्ति किमर्थम् इकोसवर्णे इत्यत्र हि पदान्तग्रहणम् अनुवर्तते इति आकरे स्पष्टम् प्लुतप्रगृह्य अचिनित्यम् इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति अस्ति तत्र द्वितीय सूत्रे पदान्ते एव इदम् इति स्पष्टमुक्तमस्ति भाष्ये कैयटे च तत्र यदि पदान्तस्य अनुवृत्तिः अस्ति तर्हि तत् पूर्वसूत्रे कृतप्रगृह्याचिनित्यम् इत्यत्रापि पदान्ते इत्यस्य अनुवृत्तिः भवेदेव इट इज फ्रॉम एन अर्लियर सूत्र द पदान्त इज सो इवन इन द अर्लियर सूत्र एवञ्च कृतप्रगृह्य इति सूत्रे तत्सम्बन्धः आवश्यकः. So, since it is coming down the series, the padanta will also be present in plutapragrihya achinityam. Tatha sati, yatra padam asti, pragrihya samyakam, pluta samyakam va padam, tasmad asipare eva prakriti bhavaha. Gavityayamaha ityatra tu, gaviti na cha na padam, go iti na padam. Kimartham, anukarya anukaranayoho abheda vivakshaya, arthavatva abhavena,
vibhakteha anutpadat. So I think we have discussed this earlier. Whenever there is anukarya and anukarana, we are imitating something. So the one which is being imitated is anukarya and the other one is anukarana. So anukarya anukaranayoho bhedaha iti ekah pakshah, abhedaha iti ekah pakshah. Abheda vivakshaya yatra abhedaha iti uchyate tada anukaranasya prithag arthavatvam nasti. Then anukarana will not carry a separate meaning. Its meaning is just a pure imitation of what is being told, and it does not have a meaning of its own. So arthavatva abhavena yadi arthavatvam nasti tarhi pratipadika samya nasti. अर्थवदधातुर प्रत्ययः प्रातिपदिकम् अर्थवत्वाभावे प्रातिपदिक संज्ञा नास्ति तदभावे विभक्तेः अनुत्पादात् सुबादि विभक्तयः न उत्पद्यन्ते यदि विभक्तिर्नास्ति तर्हि पदसंज्ञा नास्ति सुप्तिङन्तं पदम् इत्यनेन सुबन्तस्य एव पदसंज्ञा विधानात् अतः गविति च न पदम् गो इत्ययमाह इति उक्ते गो इति न पदम् यदि न पदम् तर्हि प्रकृतिभावस्य प्रसक्तिः नास्ति अतः अत्र प्रगृह्य संज्ञा यदि अस्ति तथापि दोषः नास्ति प्रत्युदाहरणं तु तादृशं स्वीकार्यं यत्र दोषः संभवति so it is a proper pratyudahana only when in the absence of whatever word you are debating in the sutra in its absence there will be some dosha in prayoga atra tu yadi ot ityatra nipatah iti nanuvartate अत्र प्रगृह्यसंज्ञा अस्ति तथापि दोषः नास्ति यतोहि प्रकृतिभावस्य प्रसक्तिर्नास्ति एवमेव सम्बुद्धिशब्द अग्रहणेऽपि यद्यपि प्रगृह्यसंज्ञा भवति तथापि दोषः न भवति तथा सति तादृशं प्रत्युदाहरणं न स्वीकरणीयम् देवो असि इत्यत्र तु यदि ओत् सूत्रे निपातग्रहणं नास्ति तर्हि देवो असि ओदन्तत्वात् प्रगृह्यसंज्ञा देवो इति पदम् पदत्वात् प्रकृतिभावः स्यात् इति दोषः संभवति तन्निवारणार्थं निपातग्रहणम् इति वक्तुं शक्यते क्लियर yes there is a question oh, sorry okay there was one question which was asked earlier idut saptamyarthe iti sutram kevalam ekam udaharanam sadhayitum एकमुदाहरणं साधयितुं न तादृशानि उदाहरणानि वेदेषु दृश्यन्ते यत्र सप्तम्यर्थे नाम सप्तमी विभक्तेः लुकि सति ईकारान्तस्य उकारान्तस्य वा सप्तम्यर्थे भवति ईकारान्तम् उकारान्तं वा भवति तत्र प्रगृह्यसंज्ञां साधयितुं तत्सूत्रम् एकमुदाहरणमिति न किन्तु लौकिकप्रयोगे न लौकिकप्रयोगे सप्तम्यर्थे केवलम् ईकारस्य उकारस्य वा प्रयोगः नास्ति वेदेषु एव तथा दृश्यते इदानीम् अन्यः प्रश्नः अस्ति वा have another question now any other questions here उच्यताम् अग्रे प्रश्नः अस्ति चेत् पुनः लेखनीयमेव यतोहि न श्रूयते भवता उच्यमानं मे बी योर microphone is not so please write it and I'll answer it
नैको सवर्णे इति सूत्रसन्दर्भः न ज्ञातः। अत्र किं वक्तुमुद्यतः भट्टोजीदीक्षितः गवित्ययमाः इत्यत्र प्रगृह्यसंज्ञासत्वेऽपि प्रकृतिभावः न भवति। किमर्थं न भवति? गो इति न पदं प्रकृतिभावस्तु पदान्तस्यैव पदस्यैव भवति, पदान्ते एव प्रकृतिभावः भवति। इदं न पदम्, अतः प्रकृतिभावः नास्ति इति तस्य विवक्षा। ऋतप्रगृह्याचिनित्यम् इत्यत्र तु पदान्तस्य एव प्रकृतिभावः इति नोच्यते किल इति प्रश्नः, आक्षेपः। यदि तत्र पदान्ते इत्युच्यते तदा इदं साधु, तत्र तु पदान्ते इति नोच्यते। तदा सः वदति तद् अग्रिमं सूत्रं यदस्ति इको सवर्णे शाकल्यस्य इति, तत्र पदान्तग्रहणम् अनुवर्तते इति भाष्ये कैयटे वा अस्ति। तत्र पदान्ते एव शाकलविधिः इति। यदि तत्र पदान्तग्रहणम् अनुवर्तते तर्हि तत् पूर्वसूत्रे ऋतप्रगृह्याचिनित्यम् इत्यत्रापि अनुवर्तेत इति तस्य विवक्षा। So if it is coming as anuvritti from an even earlier sutra, okay, it is being taken as anuvritti. Now, even though there has been no clear statement in the bhashya about whether Vrita Pragrihyachi is for Padanta or not, that has not been stated or debated. But it has been clearly stated that the next rule, next or the next after, Iko Savarne Shakalyasya Asvascha iti tu Padante eva iti spashtam. अतः तत्पूर्वसूत्रे तत्र यत् पदान्तग्रहणम् अनुवर्तते तत् पूर्वसूत्रेऽपि तस्य अनुवृत्तिः भवति। तेन किं ज्ञायते? पृथक्प्रगृह्याचि नित्यम् इत्यपि पदान्ते एव। तेन गवित्ययमाः इत्यत्र गो इत्यस्य पदत्वाभावात् तत्र प्रकृतिभावप्रसक्तिः नास्ति इति। अवगतम्? उञ्यः उञ इतौ वा प्रागुक्तम्। उञि इति निपातस्य इति शब्दे परे विकल्पेन प्रकृतिभावः भवति। उ इति विति। उ इति उञ् ञकारः इत्संज्ञकः। उ इति प्रकृतिभावपक्षे उ इति तदभावे इको एणसि इत्यनेन एणादेशे विति इति रूपम्। निपात एकाजनाङ् इति पराप्ते विभाषेयम्। एकाज् निपातः, अतः तेनैव सिद्ध्यति निपाच एकाजनाङ् इत्यनेन, किन्तु तेन नित्यं प्रगृह्यसंज्ञायां प्राप्तायाम् अनेन विकल्प्यते। उ इति अग्रिमं सूत्रम्। उञ्यः इतौ दीर्घः अनुनासिकः प्रगृह्यश्च उ इत्ययम् आदेशः वा स्यात्। Okay? So उञ्, optionally it has prakriti bhava. Optionally now it is getting an adesha called which is dirgha, anunasika and pragruhya. Yada adeshah bhavati tada iti iti rupam tadabhave viti. Ahatya rupatrayam. U iti, iti, viti. Anunasika iti. Dirgha anunasikaha ityayam adeshah bhavati ityuchyate. तेन अस्मिन् परे अर्थात् उ इत्यस्मिन् परे यरोनुनासिकेनुनासिको वा इति विकल्पः। यदेतनु इति पठसि यदेतदु इति वा। So because यदेतद् उ इत्यस्ति यरः अनुनासिके, यर्वर्णस्य अनुनासिके परे विकल्पेन अनुनासिकः आदेशः भवति इत्यतः विकल्पेन नकारादेशः। यदेतनु इति पठसि अयं वैकल्पिकः इत्यतः यदेतदु इति वा। तद्दीर्घम् इत्यादि। दीर्घः अनुनासिकः प्रगृह्यः। एतदर्थमेव तत्र अनुनासिकग्रहणम्। एतदर्थमर्थात् अनुनासिके इत्येतस्मिन् परेऽपि आदेशः स्यात् इत्येतदर्थमेव यरोनुनासिकेनुनासिको वा इत्यत्र अनुनासिकग्रहणम्। अन्यथा यरो ञमि ञं वा इत्येव वक्ष्यते। If that sutra yaronunasike would apply only when followed by the fifth letter of the varga. Prayena anunasikam ityukte tadeva udaharanam pashyamah kila. Etad murarihi, etan murarihi ityadi. Varga panchame pare anunasika sandhihi iti sadharanataya pashyamah.
किन्तु अस्मिन् अनुनासिके उ इत्यस्मिन् परे अपि अनुनासिकसन्धिः इष्यते अन्यथा यरो ञमि ञं वा इत्येव अवक्ष्यत् ञमि नाम ञमाङाणानं वर्गपञ्चमे परे ञं वा यरः स्थाने ञं वर्गपञ्चमः आदेशः इत्येव अवक्ष्यत् तथैव वक्तुं शक्यमासीत् किन्तु तद्भिन्ने अर्थात् वर्गपञ्चमभिन्ने अस्मिन् अनुनासिके परे अपि सन्धिः इष्यते अत एव यरः अनुनासिके अनुनासिकः आदेशः इति उक्तम् अग्रिमं सूत्रं मय उन्यो वो वा Okay, there is a question here. In some Sutra Patha books, I saw these two sutras are combined. Are we doing Yoga Vibhaga? Yes. I was very tempted to raise that, but I did not. Unyaha iti Yoga Vibhagaha bhashya eva kriyate. That was actually unya ityeva sutram. What happens if we just do unya it means that we will optionally get as the adesha. That will result only in two forms. One form where we have iti. The other form, if there is no adesha, then there will be sandhi. So it will be viti. So you can have only two forms. You cannot derive u iti. Right? Because unya iti ekasmineva sutre ukte. Unyaha iti dirghaha anunasikaha pragrihyaha adeshaha vikalpena bhavati ityeva arthaha. Tadeva siddhyati. U iti na siddhyati. अतः योगविभागः तत्र भाष्ये एव कृतः उन्यः इति. This is one classic example for yoga vibhaga. Maya unyo vova. Mayah parasya unyah. So which is preceded by a mai varna, vaha vasyadachi. It will optionally have a vakara adesha when followed by ach. Okay. Kimu uktam. Jasti. Kim vuktam. Ukarasya sthane vakara adesha kritah. Kimu uktam. Kim vuktam. मयः परस्य इति पराद् इति तु प्राचः प्रमादः अत्र प्राचः नाम प्रक्रियाकौमुद्यां मुच्यते उन्यः इति पञ्चमी इति स्वीकृत्य मयः परात् इति अर्थः क्रियते तत्तु प्रमादः किमर्थं षष्ठीनिर्दिष्टस्य हि आदेशः उच्यन्ते इति भाष्यात् सर्वत्र स्थानिनः नाम यस्य आदेशः विधीयते तस्मात् षष्ठी विभक्तिरेव दृश्यते न तु पञ्चमी आदेशविधौ स्थानिनः षष्ठ्याः एव न्याय्यत्वात् पञ्चम्याः तु परत्वमेव अर्थः तस्मादित्युत्तरस्य इति षष्ठी एव स्थानिनं बोधयति अतः उन्यः इति षष्ठी विभक्तिरेव वस्य असिद्धत्वात् न अनुस्वारः किं वुक्तम् इत्यस्ति मोनुस्वारः इत्यनेन मकारस्य अनुस्वारः भवति वा हलिपरे इति प्रश्नः वस्य असिद्धत्वात् इदं सूत्रं त्रिपाद्याम् अस्ति वकारः असिद्धः किमु इति उकारः अस्ति इति विचिन्त्य अनुस्वारसन्धिः न भवति मोनुस्वारः इत्यनेन 8323 this is 33 so moya unyo va is asiddha to monuswarah asiddhatvad iti atayeva idam vatvam tripadyam vidhiyate so to maintain this asiddhatva this sutra has been placed in the tripadi prakriti bhava matra badhanarthatve if the purpose of this sutra was just to overrule prakriti bhava in the absence of this sutra what would happen kimu uktam nipata ekajanang ityanena nityam prakriti bhavah syat tadbadhanartham uchyate kevalam tadeva yadi uddeshyam if the purpose were only to prevent prakriti bhava iko enachi ityena anantaram maya unyo va ityeva vakshyate so he could have easily included it in the yanadesha iko enachi iti uktva maya unyaha mayah parasya unyaha yanadeshah नाम वकारः भवति इत्येव अवक्ष्यत् एणं च अन्ववर्तयिष्यत्
Anuvrittihi Yanaha Anuvrittim Akarishyat ityarthaha. So that would have been Laghava. So he puts it in the Tripadi because Anuswara is to be prevented. Iha Maya Unyaha Itau Pare Ashtavimshati Rupani. So he says Maya Unyaha. If there is a Mai Varna, Kimu Uktam. So this is not Iti Shabda. If it is Kimu Iti, that is, there is Iti Shabda following, Ashtavimshati Rupani. There are 28 forms. How? Tathahi. Unyaha iti pragrahyatve. Kimu iti. Right? So there is optional pragrahya by Unyaha. So then you have Kimu iti. And then Vatvapakshe Kim Viti. On that, when we have Maya Unyo Vova, we have Kim Viti. Adesha. Now when followed by Iti Shabda, there is also an optional Adesha. Adesha krite Kimu iti. Iti ekam rupam. Adeshasya sthanivatvena. Sthanivad-adeshaha ityanena. Athava achah parasmin purva-vidhau ityanena. Maya Unyaha iti prakriti-bhava apavada-bhute antaratamyad anunasike vakare kim viti. So atrapi ityayam nama ui eva iti matva atrapi Maya Unyo Vova ityanena vakaradeshah kriyate. Tatha krite kim bhavati antaratamyad anunasikaha vakaraha. Atra tu kim viti ityatra niranunasikaha. Kimu इति आदेशस्य अननुनासिकत्वा क्षम्यतां स्थानिनः अननुनासिकत्वात् आदेशः अपि निरनुनासिक एव अत्र किमु इति स्थानी अनुनासिकः आदेशोऽपि अनुनासिकः किं विति इति भवति अनुनासिक अननुनासिकयोः वकारयोः so you have an anunasika vakara here and an ananunasika here उभयोः मयो यणः इति द्वित्वस्य यणो मयो द्वे वाच्ये इत्यस्ति मयः परस्य यणः द्वे वास्तः इत्यनेन द्वित्वं भवति मकारस्य अनचिच इति द्वित्वस्य च विकल्पेन so you have two forms so if you do dvitva for vakara you have 4 in all 4 you can do optional dvitva for the makara anachicha atah parasya yarah dve vastah na tu achi so anachicha iti dvitwasya ch vikalpena vatva pakshe rupashtakam you have 2 becomes 4 becomes 8 you have 8 plus 2 here which is 10 तदभावे द्वयम् अर्थात किमु इति एकं किमु इति एकं इति द्वयं दशकं दशरूपाणि प्रगृह्य संज्ञा विरह पक्षे now all this is when you have pragrihya samnya or when you have maya unyo vova so when there is no pragrihya samnya maya unyaha iti vatvasya asiddhatvat since this is asiddha ikoyan iti yaneva so there is yanadesha in kimu uktam if there is prakriti bhava optional prakriti bhava then you have vakara desha maya unyo vova so tadabhave ikoyanachi ityanena yan tasya siddhatvat monuswaraha there is monuswara anuswara because yan is siddha you have anuswara vapadantasya iti parasavarna pakshe and you do parasavarna anunasika ananunasika vakaradvayopetam so there are two vakaras now when you do parasavarna because the paravarna is vakara you have anunasika vakara as the adesha for anuswara so anunasika ananunasika vakaradvayopetam ekadasham rupam you have an 11th form which has two vakaras one anunasika and the other ananunasika anunasikasya dvitve haloyamam iti lopasya vaikalpikatvad akarane Trivakaram dvadasham rupam. Now you can do dvitva for vakara here. So then you don't do lopa because it is vaikalpika. So there is 3 vakaras is one form. There is a 12th form. Parasavarna abhava pakshe. Since the parasavarna itself is vikalpa, you have anuswara. Anuswarasya yartvat pakshike dvitve. So you have one with anuswara and you can also do dvitva for anuswara because it is under yar okay. So dve you have 2 forms there so total 14 sankalanaya chaturdasha iti shabda ikarasya
इति शब्द इकारस्य द किमु इति इत्यत्र अन्ते यः इकारः तस्य अणोप्रगृह्यस्य अनुनासिकः इति अनुनासिकविकल्पात् 28. So if you do an optional anunasika there, you end up with 28 forms. Confused? So किं भवति? किमु इति इत्यस्ति. प्रगृह्य संज्ञा पक्षे किं भवति? किमु इति उन्यः इत्यनेन विकल्पेन प्रगृह्य संज्ञा. प्रगृह्य संज्ञायां सत्यां मय उन्यो वो वा इति तस्य किं तेन उकारस्य वकारादेशः. अयं तु प्रगृह्य संज्ञा पक्षे एव प्रगृह्य संज्ञा अस्ति तथापि तत्र प्रकृतिभावं बाधित्वा वकारादेशः विधीयते. प्रगृह्य संज्ञा अस्ति तथापि प्रकृतिभावं बाधित्वा वक्त्वं विधीयते. किं विति इति रूपम्. तत्र वकारस्य यणोमयो द्वे वाच्ये इत्यनेन द्वित्वविकल्पे किं भवति? वकारद्वयं किं विति इति तृतीयं रूपम्. मकारस्यापि द्वित्वे अनचि च इत्यनेन मकारस्य द्वित्वे मकारद्वयं वकारद्वयम् इति चतुर्थं रूपम्. इदानीम् अत्र वकारद्वये पक्षे मकारस्य द्वित्वे कृते मकारद्वयं वकारद्वयम् अत्रैव द्वित्वं कर्तुं शक्यते. सो जस्ट अ सेकेंड. सो किं विति इत्यत्र केवलं मकारस्य द्वित्वे कृते अनचि च इत्यनेन तदा मकारद्वयम् एकः वकारः. Okay, so there are 5 forms here. Now one is you have unyah इत्यनेन प्रगृह्य संज्ञा. उ इति आदेशः अपि विकल्पेन विधीयते. So you have किमु इति उ आदेशः. आदेशे कृते स्थानिवद्भामात् मयं योमो वा इत्यनेन वक्त्वं तदा तु अनुनासिकः वकारः आदेशः भवति. तदा सप्तमं रूपम्. यणोमयो द्वे वाच्ये इत्यनेन अनुनासिकवकारस्य द्वित्वं तदा वद्वयम् एकः मकारः. अत्र मकारस्य द्वित्वे मद्वयं वद्वयम्. अस्यां दशायाम् एकः मकारः एकः वकारः. तत्र द्वित्वे केवल मकारस्य द्वित्वे कृते मद्वयम् एकः वकारः. So you see, so here if we do dvitva for makara you get 2 makaras 2 vakaras. At this stage kim viti ityatra yadi kevala makarasya dvitvam kriyate tada kim viti makaradvayam ekah vakarah. Evam atrapi वकारस्य द्वित्वे कृते यदि मकारस्य द्वित्वं तर्हि मद्वयं वद्वयं. यदि वकारस्य द्वित्वं विना केवल मकारस्य द्वित्वं क्रियते तर्हि मद्वयं एकः वकारः. Okay, so you have 5 plus 5 10. Clear? Any questions here? Yes, Yogesh. लिख्यतां प्रश्नः. पुण्यः इत्यत्र प्रगृह्य संज्ञायाः किं प्रयोजनम् अत्र दृश्यते किल. किमु इति वैकल्पिकः प्रकृतिभावः. मयोन्यो वो वा इति तु प्रकृतिभावं विकल्पेन बाधते. पक्षे वकारः तदभावे प्रकृतिभावः दृश्यते एव. किमु इति कुत्रापि किमु इति एकं रूपम्. अत एव एतद् रूपं सिद्ध्यति. यदि प्रगृह्य संज्ञा नास्ति तर्हि एतदेव किमु इति रूपं न स्यात्. So all these are forms. So there are 10 forms here. So idanim प्रकृतिभावस्य अभावे प्रगृह्य संज्ञायाः अभावे प्रगृह्य संज्ञा पक्षे 10 रूपाणि. प्रगृह्य संज्ञायाः अभावे किं भवति? किं विति इत्यत्र इको एणचि इत्यनेन एणादेशः. इको एणचि इति एणि कृते
मोनुस्वारः इत्यनेन अनुस्वारादेशः क्रियते किं विति इति अनुस्वारस्य विकल्पेन परसवर्णः वापदान्तस्य इत्यनेन अतः अनुस्वारस्य एकं रूपं परसवर्णस्य एकं रूपं किं विति इति अनुनासिकवकारद्वयम् अत्र तु अनुस्वारः वकारः इति रूपद्वयम् अत्र तु एकः अनुनासिकवकारः अपरः निरनुनासिकः इदानीम् अनचिच इत्यनेन अनुस्वारस्य द्वित्वम् so you have two anuswaras don't ask me how to pronounce this is all very theoretical just theoretical you cannot pronounce two anunasika two see we have seen all this I'll come to this after we finish this so there are two anunasikas sorry two anuswaras atra anunasika-dvayam anachicha ityanena vakarasya dvitve kim iti ityatra so there are four forms single anuswara double anuswara two vakaras three vakaras so there are four forms when there is no pragrahya samya okay so sarvesham anunasika vikalpena in all these forms you have ikara kim viti ityatra takarottaraha yah akarah tasya vikalpena anunasikah anopragrahyasya anunasikah kimu iti ityadi ante ikarasya anunasikah kriyate tadvikalpena ashtavimshatih so there are 28 forms theoretically this is not possible to pronounce most of these if you look at other cases which are told in the Kaumudi itself say 108 forms of Samskrta or Gavaksha whatever you have it is all just a theoretical calculation it is impossible to pronounce Dvitva for some of the many of those and Kayyata also says that say in those cases you also see there are three vakaras is it possible to pronounce three no it says more than two if you are doing dvitva it is all the ucharana bhedah na drishyate so there is no bheda in ucharana which you can see and it is impossible to pronounce some of those forms so it is just a theoretical discussion of how the sutras apply it is for not for prayoga jnana it is for sutra jnana how do sutras apply I mean you have interaction between sutras this sutras applies and then that is just to clarify in the mind the conditions for the different sutras and to find out how they apply in relation to each other pragrihya samya pakshe kim bhavati tadabhave kim bhavati katham sutrani pravartante katham siddhatvam asiddhatvam va pravartate ityadi jnanarthameva it is for the knowledge of the operation of the sutras and not for pronunciation okay so that is one thing we have to keep in mind in all these exercises whether it is here it is just 28 we have done 508 and others in the Kaumudi so all that is obvious it is not for pronunciation or prayoga jnana sutra jnanarthameva tat katham sutrani pravartante ityetadarthameva okay any questions other than these So the next prakarana is Hal Sandhi prakarana. We have finished with Ach Sandhi and Prakriti Bhava which was a part of Ach Sandhi. So the next Sandhi is Hal Sandhi prakarana, next prakarana. So the first sutra there is Stoshchunashchuhu. Stoho iti samahara dvandvaha. Sautram pumstvam iti manoramayam. Stu iti padam. Sakaraha tavargaha militva stu iti. Tatra prashnadvayam asti. Yadi समाहारद्वन्द्वः तर्हि नपुंसकलिङ्गं स्यात् स्तुनः यथा मधुनः तथा स्तुनः इति स्यात् यदि इतरेतरद्वन्द्वः तर्हि द्वयं स्यात् द्विवचनं स्यात् सकारश्च तु च इति उक्ते स्तु इति स्यात् अथवा गुरोः गुर्वोः इति वत् स्तुवोः इति स्यात् इतरेतरः अपि नास्ति समाहारः अपि नास्ति कथम् इति प्रश्नः तत्र समाहारद्वन्द्वः Sautram pumstvam. So we will see this in the next class.
ध्यायन् ध्यायम् परम् ब्रह्म स्मारम् स्मारम् गुरोर्गिरः सिद्धान्तकौमुदी व्याख्याम् कुर्मः प्रौढमनोरमा।